श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायो जराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् 19 पाठे तत्र आदौ तावत् अस्माभिः बर्हहिंसायाम् इति धातोः रूपाणि पठितानि। तदनन्तरं तत्र गर्दशब्दे गर्ध अभिकाङ्क्षायाम् इति केचिदत्र पठन्ति इति कृत्वा येषां त्रयाणां धातूनामपि रूपाणि उक्तानि। तदनन्तरं गुर्दपूर्वनिकेतने जसि रक्षणे मोक्षणे इति केचित् कथयन्ति एतं धातुं जसि इत्येतं। ततः ईडस्तुतौ, तदनन्तरं जसुहिंसायां, ततः पिडिसङ्घाते इति एते धातवः पठिताः। ततः रुषरोषे अयं धातुः पठ्यमानः अस्ति। अस्य धातोः तत्र लट आरभ्य लोटं यावन्ति रूपाणि सर्वाणि अपि अस्माभिः उक्तानि। लोटं यावत् सर्वाणि रूपाणि उक्तानि। इदानीम् अग्रे लङ आरभ्य रूपाणि वक्तव्यानि सन्ति। तत्र गतपाठे व्याख्यागतः भागः यः कोऽपि न पठितः, अतः व्याख्या भागः स्मर्तव्यः इति नास्ति। अयम् अस्मत्क्रमे 19 पाठः सम्पन्नः अभूत्। अधुना तावत् चुरादिप्रकरणस्य अस्य 20 पाठः अथवा 20तमः पाठः अस्माकं क्रमे आरब्धो भवति। अस्मिन् 20 पाठे वयं तदेव रुषधातोः लङि परस्मैपदे रूपाणि आदौ वदामः। अरोषयत्, अरोषयताम्, अरोषयन्, अरोषयः, अरोषयतम्, अरोषयत, अरोषयम्, अरोषयाव, अरोषयाम। आत्मनेपदपक्षे अरोषयत, अरोषयेताम्, अरोषयन्त, अरोषयथाः, अरोषयेथाम्, अरोषयध्वम्, अरोषये, अरोषयावहि, अरोषयामहि। ततः विधिलिङि परस्मैपदपक्षे रोषयेत्, रोषयेताम्, रोषयेयुः, रोषयेः, रोषयेतम्, रोषयेत, रोषयेयम्, रोषयेव, रोषयेम। आत्मनेपदपक्षे रोषयेत, रोषयेयाताम्, रोषयेरन्, रोषयेथाः, रोषयेयाथाम्, रोषयेध्वम्, रोषयेय, रोषयेवहि, रोषयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे रोष्यात्, रोष्यास्ताम्, रोष्यासुः, रोष्याः, रोष्यास्तम्, रोष्यास्त, रोष्यासं, रोष्यास्व, रोष्यास्म। आत्मनेपदपक्षे रोषयिषीष्ट, रोषयिषीयास्ताम्, रोषयिषीरन्, रोषयिषीष्ठाः, रोषयिषीयास्थाम्, रोषयिषीढ्वम्, रोषयिषीय, रोषयिषीवहि, रोषयिषीमहि। ततः लुङि परस्मैपदपक्षे अरूरुषत्, अरूरुषताम्, अरूरुषन्, अरूरुषः, अरूरुषतम्, अरूरुषत, अरूरुषम्, अरूरुषाव, अरूरुषाम। आत्मनेपदपक्षे अरूरुषत, अरूरुषेताम्, अरूरुषन्त, अरूरुषथाः, अरूरुषेथाम्, अरूरुषध्वम्, अरूरुषे, अरूरुषावहि, अरूरुषामहि इति इमानि रूपाणि भवन्ति। तदनन्तरम् अग्रे लृङ्लकारः भवति। तस्य परस्मैपदपक्षे अरोषयिष्यत्, अरोषयिष्यताम्, अरोषयिष्यन्, अरोषयिष्यः, अरोषयिष्यतम्, अरोषयिष्यत, अरोषयिष्यम्, अरोषयिष्याव, अरोषयिष्याम। आत्मनेपदपक्षे
अरोषयिष्यत अरोषयिष्येताम् अरोषयिष्यन्त अरोषयिष्यथाः अरोषयिष्येथाम् अरोषयिष्यध्वम् अरोषयिष्ये अरोषयिष्यावहि अरोषयिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। अत्र मूले अस्ति रुट इत्येके, नाम अत्र रुट इति धातुमपि केचन पठन्ति। तस्य णिचि पुगन्तलघुपदगुणे च रोटि इति धातुः भवति। तस्य लटिपरस्मैपदपक्षे रोटयति रोटयतः रोटयन्ति रोटयसि रोटयथः रोटयथ रोटयामि रोटयावः रोटयामः। आत्मनेपदपक्षे रोटयते रोटयेते रोटयन्ते रोटयसे रोटयेथे रोटयध्वे रोटये रोटयावहे रोटयामहे इति इमानि रूपाणि भवन्ति। तदनन्तरं तत्र लिटि परस्मैपदपक्षे रोटयाञ्चकार रोटयाञ्चक्रतुः रोटयाञ्चक्रुः रोटयाञ्चकर्थ रोटयाञ्चक्रतुः रोटयाञ्चक्र रोटयाञ्चकार रोटयाञ्चकर रोटयाञ्चक्रुव रोटयाञ्चक्रुम। भुवः अनुप्रयोगे रोटयां बभूव रोटयां बभूवतुः रोटयां बभूवुः रोटयां बभूविथ रोटयां बभूवथुः रोटयां बभूव रोटयां बभूव रोटयां बभूविव रोटयां बभूविम। असः अनुप्रयोगे रोटयामास रोटयामासतुः रोटयामासुः रोटयामासिथ रोटयामासथुः रोटयामास रोटयामास रोटयामासिव रोटयामासिम। आत्मनेपदपक्षे रोटयाञ्चक्रे रोटयाञ्चक्राते रोटयाञ्चक्रिरे रोटयाञ्चक्रुषे रोटयाञ्चक्राथे रोटयाञ्चक्रुड्ढे रोटयाञ्चक्रे रोटयाञ्चक्रुवहे रोटयाञ्चक्रुमहे। ततः लृटि परस्मैपदपक्षे रोटयिष्यति रोटयिष्यतः रोटयिष्यन्ति रोटयिष्यसि रोटयिष्यथः रोटयिष्यथ रोटयिष्यामि रोटयिष्यावः रोटयिष्यामः। आत्मनेपदपक्षे रोटयिष्यते रोटयिष्येते रोटयिष्यन्ते रोटयिष्यसे रोटयिष्येथे रोटयिष्यध्वे रोटयिष्ये रोटयिष्यावहे रोटयिष्यामहे। ततः लोटि परस्मैपदपक्षे रोटयतु रोटयतात् रोटयतां रोटयन्तु रोटय रोटयतात् रोटयतं रोटयत रोटयामि रोटयाव रोटयाम। आत्मनेपदपक्षे रोटयतां रोटयेतां रोटयन्तां रोटयस्व रोटयेथां रोटयध्वं रोटयै रोटयावहै रोटयामहै। ततः लङि परस्मैपदपक्षे अरोटयत् अरोटयताम् अरोटयन् अरोटयः अरोटयतम् अरोटयत अरोटयम् अरोटयाव अरोटयाम। आत्मनेपदपक्षे अरोटयत अरोटयेताम् अरोटयन्त अरोटयथाः अरोटयेथाम् अरोटयध्वम् अरोटये अरोटयावहि अरोटयामहि। ततः विधिलिङि परस्मैपदपक्षे रोटयेत् रोटयेतां रोटयेयुः रोटयेः रोटयेतं रोटयेत रोटयेयं रोटयेव रोटयेम। आत्मनेपदपक्षे रोटयेत रोटयेयातां रोटयेरन् रोटयेधाः रोटयेयाथां रोटयेध्वं रोटयेय रोटयेवहि रोटयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे रोट्यात् रोट्यास्तां रोट्यासुः रोट्याः रोट्यास्तं रोट्यास्त रोट्यासं रोट्यास्व रोट्यास्म। आत्मनेपदपक्षे रोटयिषीष्ट रोटयिषीयास्तां रोटयिषीरन् रोटयिषीष्ठाः रोटयिषीयास्थां रोटयिषीढ्वं रोटयिषीय रोटयिषीवहि रोटयिषीमहि। लुङि परस्मैपदपक्षे अरूरुटत् अरूरुटताम् अरूरुटन् अरूरुटः अरूरुटतम् अरूरुटत अरूरुटम् अरूरुटाव अरूरुटाम। आत्मनेपदपक्षे अरूरुटत अरूरुटेताम् अरूरुटन्त अरूरुटथाः अरूरुटेथाम् अरूरुटध्वम् अरूरुटे अरूरुटावहि अरूरुटामहि। लृङि परस्मैपदपक्षे अरोटयिष्यत् अरोटयिष्यताम् अरोटयिष्यन् अरोटयिष्यः अरोटयिष्यतम् अरोटयिष्यत अरोटयिष्यम् अरोटयिष्याव अरोटयिष्याम। आत्मनेपदपक्षे अरोटयिष्यत अरोटयिष्येताम् अरोटयिष्यन्त अरोटयिष्यथाः अरोटयिष्येथाम् अरोटयिष्यध्वम् अरोटयिष्ये अरोटयिष्यावहि अरोटयिष्यामहि। ततः अग्रे धातुः भवति डिपक्षेपे क्षेपणार्थकः अयं धातुः भवति। णिचि लघुपदगुणे च सति डेपि इति धातुः अत्र सम्पन्नः भवति। अस्य लटि परस्मैपदपक्षे तत्र डेपयति डेपयतः डेपयन्ति डेपयसि डेपयथः डेपयथ डेपयामि डेपयावः डेपयामः। आत्मनेपदपक्षे
डेपयते डेपयेते डेपयन्ते डेपयसे डेपयेथे डेपयद्धे डेपये डेपयावहे डेपयामहे। ततः लिटि परस्मैपदपक्षे डेपयाञ्चकार डेपयाञ्चक्रतुः डेपयाञ्चक्रुः डेपयाञ्चकर्थ डेपयाञ्चक्रतुः डेपयाञ्चक्र डेपयाञ्चकार डेपयाञ्चकर डेपयाञ्चकृव डेपयाञ्चकृम। आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे डेपयां बभूव डेपयां बभूवतुः डेपयां बभूवुः डेपयां बभूविथ डेपयां बभूवथुः डेपयां बभूव डेपयां बभूव डेपयां बभूविव डेपयां बभूविम। ततः आम् अग्रे असः अनुप्रयोग डेपयामास डेपयामासतुः डेपयामासुः डेपयामासिथ डेपयामासथुः डेपयामास डेपयामास डेपयामासिव डेपयामासिम। तदनन्तरम् आत्मनेपदपक्षे डेपयाञ्चक्रे डेपयाञ्चक्राते डेपयाञ्चक्रिरे डेपयाञ्चक्रुषे डेपयाञ्चक्राथे डेपयाञ्चक्रुड्भे डेपयाञ्चक्रे डेपयाञ्चकृवहे डेपयाञ्चकृमहे। लुटि परस्मैपदपक्षे डेपयिता डेपयितारु डेपयितारः डेपयितासे डेपयितास्तासाथे डेपयिताध्वे डेपयिताहे डेपयितास्वहे डेपयितास्महे। आत्मनेपदपक्षे डेपयिता डेपयितारु डेपयितारः डेपयितासे डेपयितासाथे डेपयिताध्वे डेपयिताहे डेपयितास्वहे डेपयितास्महे। ततः लृटि परस्मैपदपक्षे डेपयिष्यति डेपयिष्यतः डेपयिष्यन्ति डेपयिष्यसि डेपयिष्यथः डेपयिष्यथः डेपयिष्यामि डेपयिष्यावः डेपयिष्यामः। आत्मनेपदपक्षे डेपयिष्यते डेपयिष्येते डेपयिष्यन्ते डेपयिष्यसे डेपयिष्येथे डेपयिष्यध्वे डेपयिष्ये डेपयिष्यावहे डेपयिष्यामहे। ततः लोटि परस्मैपदपक्षे डेपयतु डेपयतात् डेपयतां डेपयन्तु डेपय डेपयतात् डेपयतं डेपयत डेपयानि डेपयाव डेपयाम। आत्मनेपदपक्षे डेपयतां डेपयेतां डेपयन्तां डेपयस्व डेपयेथां डेपयद्धं डेपयै डेपयावहै डेपयामहै। तदनन्तरं लङि परस्मैपदपक्षे अडेपयत् अडेपयताम् अडेपयन् अडेपयः अडेपयतम् अडेपयता अडेपयम् अडेपयाव अडेपयाम। आत्मनेपदपक्षे अडेपयता अडेपयेताम् अडेपयन्ता अडेपयथाः अडेपयेथाम् अडेपयद्धम् अडेपये अडेपयावहि अडेपयामहि। ततः विधिलिङि परस्मैपदपक्षे डेपयेत डेपयेतां डेपयेयुः डेपयेः डेपयेतं डेपयेत डेपयेयं डेपयेव डेपयेम। आत्मनेपदपक्षे डेपयेत डेपयेयातां डेपयेरन् डेपयेथाः डेपयेयाथां डेपयेध्वं डेपयेय डेपयेवहि डेपयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे डेप्यात् डेप्यास्तां डेप्यासुः डेप्याः डेप्यास्तं डेप्यास्त डेप्यासं डेप्यास्व डेप्यास्म। आत्मनेपदपक्षे डेपयिषीष्ट डेपयिषीयास्तां डेपयिषीरन् डेपयिषीष्ठाः डेपयिषीयास्थां डेपयिषीढ्वं डेपयिषीय डेपयिषीवहि डेपयिषीमहि। ततः लुङि परस्मैपदपक्षे अडीडिपत् अडीडिपताम् अडीडिपन् अडीडिपः अडीडिपतम् अडीडिपत अडीडिपम् अडीडिपाव अडीडिपाम। आत्मनेपदपक्षे अडीडिपता अडीडिपेताम् अडीडिपन्त अडीडिपथाः अडीडिपेथाम् अडीडिपध्वम् अडीडिपे अडीडिपावहि अडीडिपामहि। ततः लृङि परस्मैपदपक्षे अडेपयिष्यत् अडेपयिष्यताम् अडेपयिष्यन् अडेपयिष्यः अडेपयिष्यतम् अडेपयिष्यत अडेपयिष्यम् अडेपयिष्याव अडेपयिष्याम। आत्मनेपदपक्षे अडेपयिष्यत अडेपयिष्येताम् अडेपयिष्यन्त अडेपयिष्यथाः अडेपयिष्येथाम् अडेपयिष्यध्वम् अडेपयिष्ये अडेपयिष्यावहि अडेपयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः भवति ष्टुप समुच्छ्राये इति। शोपदेशः एषः वर्तते। अतः धात्वादिशस्सः इत्यनेन षकारस्य स्तकारः भवति स्तुप् इति सिद्धः भवति। स्तुप् इति धातोः णिचिपरतः लघुपदगुणे सति स्तोपि इति धातुः अत्र सिद्धः भवति। अतः लटिपरस्मैपदपक्षे स्तोपयति स्तोपयतः स्तोपयन्ति स्तोपयसि स्तोपयथः स्तोपयथ स्तोपयामि स्तोपयावः स्तोपयामः। आत्मनेपदपक्षे स्तोपयते स्तोपयेते स्तोपयन्ते स्तोपयसे स्तोपयेथे स्तोपयध्वे स्तोपये स्तोपयावहे स्तोपयामहे। ततः लिटि परस्मैपदपक्षे स्तोपयाञ्चकार स्तोपयाञ्चक्रतुः स्तोपयाञ्चक्रुः स्तोपयाञ्चकर्थ स्तोपयाञ्चक्रतुः स्तोपयाञ्चक्र स्तोपयाञ्चक्रतुः
चकारस्तोपयान् चकरस्तोपयान् चक्रुवस्तोपयान् चक्रुम। ततः भुवः अनुप्रयोगः स्तोपयां बभूव स्तोपयां बभूव तुः स्तोपयां बभूवुः स्तोपयां बभूविधः स्तोपयां बभूव थुः स्तोपयां बभूव स्तोपयां बभूव स्तोपयां बभूविव स्तोपयां बभूविम। असः अनुप्रयोगे स्तोपयामास स्तोपयामास तुः स्तोपयामासुः स्तोपयामासिथः स्तोपयामासथुः स्तोपयामास स्तोपयामास स्तोपयामासिव स्तोपयामासिम। आत्मनेपदपक्षे स्तोपयान् चक्रे स्तोपयान् चक्राते स्तोपयान् चक्रिरे स्तोपयान् चक्रिषे स्तोपयान् चक्राथे स्तोपयान् चक्रुध्वे स्तोपयान् चक्रे स्तोपयान् चक्रुवहे स्तोपयान् चक्रुमहे। लुटिपरस्मैपदपक्षे स्तोपयिता स्तोपयितारौ स्तोपयितारः स्तोपयितासे स्तोपयितासाथे स्तोपयिताध्वे स्तोपयिताहे स्तोपयितास्वहे स्तोपयितास्महे। आत्मनेपदपक्षे स्तोपयिता स्तोपयितारौ स्तोपयितारः स्तोपयिता क्षन्तव्यः। परस्मैपदपक्षे मया सम्यक् न उक्तं, पुनः वदामि। स्तोपयिता स्तोपयितारौ स्तोपयितारः स्तोपयितासि स्तोपयितास्थः स्तोपयितास्थः स्तोपयितास्मि स्तोपयितास्वः स्तोपयितास्मः। आत्मनेपदपक्षे स्तोपयिता स्तोपयितारौ स्तोपयितारः स्तोपयितासे स्तोपयितासाथे स्तोपयिताध्वे स्तोपयिताहे स्तोपयितास्वहे स्तोपयितास्महे। ततः अग्रे लृट्लकारे परस्मैपदपक्षे स्तोपयिष्यति स्तोपयिष्यतः स्तोपयिष्यन्ति स्तोपयिष्यसि स्तोपयिष्यथः स्तोपयिष्यथ स्तोपयिष्यामि स्तोपयिष्यावः स्तोपयिष्यामः। आत्मनेपदपक्षे स्तोपयिष्यते स्तोपयिष्येते स्तोपयिष्यन्ते स्तोपयिष्यसे स्तोपयिष्येथे स्तोपयिष्यध्वे स्तोपयिष्ये स्तोपयिष्यावहे स्तोपयिष्यामहे। ततः लोटिपरस्मैपदपक्षे स्तोपयतु स्तोपयतात् स्तोपयतां स्तोपयन्तु स्तोपयथाः नैव स्तोपयतात् स्तोपयतं स्तोपयत स्तोपयानि स्तोपयाव स्तोपयाम। आत्मनेपदपक्षे स्तोपयतां स्तोपयेतां स्तोपयन्तां स्तोपयथाः स्तोपयेथां स्तोपयध्वं स्तोपयै स्तोपयावहै स्तोपयामहै। ततः लङि परस्मैपदपक्षे अस्तोपयत् अस्तोपयताम् अस्तोपयन् अस्तोपयः अस्तोपयतम् अस्तोपयत अस्तोपयम् अस्तोपयाव अस्तोपयाम। आत्मनेपदपक्षे अस्तोपयत अस्तोपयेताम् अस्तोपयन्त अस्तोपयथाः अस्तोपयेथाम् अस्तोपयध्वम् अस्तोपये अस्तोपयावहि अस्तोपयामहि। ततः विधिलिङि परस्मैपदपक्षे स्तोपयेत् स्तोपयेतां स्तोपयेयुः स्तोपयेः स्तोपयेतं स्तोपयेत स्तोपयेयं स्तोपयेव स्तोपयेम। आत्मनेपदपक्षे स्तोपयेत स्तोपयेयातां स्तोपयेरन् स्तोपयेथाः स्तोपयेयाथां स्तोपयेध्वं स्तोपयेय स्तोपयेवहि स्तोपयेमहि। ततः आशीलिङि परस्मैपदपक्षे स्तोप्यात् स्तोप्यास्तां स्तोप्यासुः स्तोप्याः स्तोप्यास्तं स्तोप्यास्त स्तोप्यासं स्तोप्यास्व स्तोप्यास्म। आत्मनेपदपक्षे स्तोपयिषीष्ट स्तोपयिषीयास्तां स्तोपयिषीरन् स्तोपयिषीष्ठाः स्तोपयिषीयास्थां स्तोपयिषीढ्वं स्तोपयिषीय स्तोपयिषीवहि स्तोपयिषीमहि। तदनन्तरं लुटि लुङि तत्र अतुष्टुपत् अतुष्टुपताम् अतुष्टुपन् अतुष्टुपः अतुष्टुपतम् अतुष्टुपत अतुष्टुपम् अतुष्टुपाव अतुष्टुपाम। आत्मनेपदपक्षे अतुष्टुपत अतुष्टुपेताम् अतुष्टुपन्त अतुष्टुपथाः अतुष्टुपेथाम् अतुष्टुपध्वम् अतुष्टुपे अतुष्टुपावहि अतुष्टुपामहि। ततः लृङि परस्मैपदपक्षे अस्तोपयिष्यत् अस्तोपयिष्यताम् अस्तोपयिष्यन् अस्तोपयिष्यः अस्तोपयिष्यतम् अस्तोपयिष्यत अस्तोपयिष्यम् अस्तोपयिष्याव अस्तोपयिष्याम। आत्मनेपदपक्षे अस्तोपयिष्यत अस्तोपयिष्येताम् अस्तोपयिष्यन्त अस्तोपयिष्यथाः अस्तोपयिष्येथाम् अस्तोपयिष्यध्वम् अस्तोपयिष्ये अस्तोपयिष्यावहे अस्तोपयिष्यामहे। तदनन्तरं अत्र केचन धातवः सम्पन्नः। अग्रे विशेषः कश्चन उच्यमानः वर्तते। तत्र मूले उक्तम् आकुस्मात् आत्मनेपदिनः इति। कथयति व्याख्याता अत्र आकुस्मात् इत्यत्र
आङ् अभिविधौ इति मत्वा आह। आङ्गः अर्थद्वयं खलु, आङ् अभिविधिः, आङ् मर्यादा। अभिविधिः नाम तेन सह, मर्यादा नाम तेन विना इति पूर्वं पठन्तः स्मः खलु वयम्। अस्तु, मूले कथयति कुस्मनाम्नो वा इति वक्ष्यते, नाम अग्रे धातुः वक्ष्यते कुस्मनाम्नः, कुस्म इति धातुः वक्ष्यते इति भावः। एवं खलु। तमभिव्याप्येति मूले उक्तं खलु, कुस्मनाम्नो वा इति वक्ष्यते, तमभिव्याप्य इत्यर्थः। नाम इतः प्रायः ऊनचत्वारिंशत् धातवः भवन्ति, यत् आकुस्मीयाः इत्युच्यन्ते। आकुस्म नाम चुरादौ आकुस्मादि, चुरादौ आकुस्मीयः गणः एषः एकः वर्तते। नाम इतः आरभ्य, कुतः चित इत्यतः आरभ्य कुस्म इति धातुं यावत् इति भावः। तमभिव्याप्य नाम कुस्म इत्यपि एषु अन्तर्भवति, चितादिषु, चित इति धातोः आरभ्य। अत्र कश्चन विशेषः वक्ष्यते। कथयति नाम एते आत्मनेपदिनः इति भवन्ति इत्युच्यते खलु। नाम विशेषेण एते आत्मनेपदिनः एव, अत्र परस्मैपदीरूपाणि न भवन्ति। कथयति ननु णिचश्च इति सिद्धे आत्मनेपदविधानं व्यर्थम्। एवं खलु, वयं तु आरम्भे एव पठितवन्तः णिचश्च इति भवति, नाम ण्यन्तात् धातोः परस्मैपदप्रत्ययोऽपि भवति, आत्मनेपदप्रत्ययोऽपि भवति, वा न वा? अतः किमर्थम् आत्मनेपदिनः एते धातुपाठे विशेषेण आकुस्मीयानाम् आत्मनेपदित्वेन विधानं कुतः क्रियमाणम् अस्ति इति चेत्, इत्यतः आह अकर्तृगामीति मूले पश्यन्तु, अकर्तृगामी फलार्थमिदम् इति। एवं खलु। नाम अत्र पश्यन्तु, कर्तृगामी यदा क्रियाफलं भवति तदा आत्मनेपदं भवति इति खलु वयं वदामः। णिचश्च इत्यनेन किं विहितं, नाम कर्तृगामी क्रियाफलं यदा तदा ण्यन्तेभ्यः धातुभ्यः आत्मनेपदं, परगामी यदा क्रियाफलं तदा परस्मैपदं। परन्तु अत्र अकर्तृगामी फलार्थं, नाम अत्र अपि इति योजनेन समन्वयनं कर्तव्यं। नाम नाम अकर्तृगामी नाम परगामी क्रियाफलं यदि अस्ति तथापि तत्र आत्मनेपदत्वमेव भवतु, तदर्थं विशेषेण विधानमिदं कृतं वर्तते। अतः परस्मै पदपक्षे अत्र रूपाणि न भवन्ति इति भावः। यथा एधवृद्धौ इति धातुः अस्ति खलु, तस्य कर्तृगामित्वं वा भवतु परगामित्वं वा भवतु, फलस्य सर्वदा आत्मनेपदत्वमेव भवति। एवं खलु। उभयपदिनः ये धातवः तेषु एवं भवति। आम्, इदानीं परगामी क्रियाफलं चेत् परस्मैपदम्, कर्तृगामी क्रियाफलं चेत् आत्मनेपदम्, एवं खलु। परन्तु अत्र तथा नास्ति, अत्र आत्मनेपदत्वमेव भवति। अकर्तृगामी क्रियाफलार्थम् अपि आत्मनेपदमेव भवतु, तदर्थं आकुस्मादात्मनेपदिनः इति उच्यते इति भावः। एवं खलु। अग्रे पुनः कश्चन विशेषः चर्च्यमानः अस्ति। अस्तु, तद् अग्रे अस्ति, आदौ रूपाणि वयं वदामः। धातुः अस्ति अग्रे, कः? चितसञ्चेतने इति अस्ति, सकर्मकः। एकविधमेव रूपं, चेतयते लटः रूपं दत्तमस्ति, केवलम् आत्मनेपदे एव। अचीचितता एतत् लुङि प्रदत्तं वर्तते। सर्वाणि रूपाणि वदामः। णिचि लघुपदगुणे चेति इति धातुः भवति। अतः लटि चेतयते, चेतयेते, चेतयन्ते, चेतयसे, चेतयेथे, चेतयध्वे, चेतये, चेतयावहे, चेतयामहे। लिटि चेतयाञ्चक्रे, चेतयाञ्चक्राते, चेतयाञ्चक्रिरे, चेतयाञ्चकृषे, चेतयाञ्चक्राथे, चेतयाञ्चकृड्वे, चेतयाञ्चक्रे, चेतयाञ्चकृवहे, चेतयाञ्चकृमहे। भुवः असः च अनुप्रयोगे तु परस्मैपदमेव भविष्यति, आं प्रत्ययवत क्रियोनुप्रयोगस्य इति पठितत्वात्। अस्तु, भुवः अनुप्रयोगे चेतयां बभूव, चेतयां बभूवतुः, चेतयां बभूवुः, चेतयां बभूविथ, चेतयां बभूवथुः, चेतयां बभूव, चेतयां बभूव, चेतयां बभूविव, चेतयां बभूविम। असः अनुप्रयोगे
चेतयामास चेतयामासतुः चेतयामासुः चेतयामासिथ चेतयामासथुः चेतयामास चेतयामास चेतयामासिव चेतयामासिम लुटि चेतयिता चेतयितारौ चेतयितारः चेतयितासे चेतयितासाथे चेतयिताद्धे चेतयिताहे चेतयितास्वहे चेतयितास्महे लृटि चेतयिष्यते चेतयिष्येते चेतयिष्यन्ते चेतयिष्यसे चेतयिष्येथे चेतयिष्यध्वे चेतयिष्ये चेतयिष्यावहे चेतयिष्यामहे लोटि चेतयतां चेतयेतां चेतयन्तां चेतयस्व चेतयेथां चेतयध्वं चेतयै चेतयावहै चेतयामहै लङि अचेतयत अचेतयेताम् अचेतयन्त अचेतयथाः अचेतयेथाम् अचेतयध्वम् अचेतये अचेतयावहि अचेतयामहि विधिलिङि चेतयेत चेतयेयातां चेतयेरन् चेतयेथाः चेतयेयाथां चेतयेध्वं चेतयेय चेतयेवहि चेतयेमहि आशीर्लिङि चेतयिषीष्ठ चेतयिषीयास्तां चेतयिषीरन् चेतयिषीष्ठाः चेतयिषीयास्तां चेतयिषीढ्वं चेतयिषीय चेतयिषीवहि चेतयिषीमहि एतत् आशीर्लिङ्गे अस्ति। इदानीं लुङि अचीचितता अचीचितेताम् अचीचितन्त अचीचितथाः अचीचितेथाम् अचीचितध्वम् अचीचिते अचीचितावहि अचीचितामहि लृङि अचेतयिष्यत अचेतयिष्येताम् अचेतयिष्यन्त अचेतयिष्यथाः अचेतयिष्येथाम् अचेतयिष्यध्वम् अचेतयिष्ये अचेतयिष्यावहि अचेतयिष्यामहि अग्रे दशिदंशने दंशयते अददंशत इति रूपद्वयम् एकः लटः अपरः च लुङः उक्तं वर्तते रूपम् एकं रूपं लटः एकं रूपं च लुङः अस्तु वयं क्रमशः वदामः इदित् अस्ति एषः धातुः नुं भवति णिचि परतः दंशि इति धातुः सिद्धो भवति अतः अस्य तत्र लटि दंशयते दंशयेते दंशयन्ते दंशयसे दंशयेथे दंशयध्वे दंशये दंशयावहे दंशयामहे लिटि दंशयाञ्चक्रे दंशयाञ्चक्राते दंशयाञ्चक्रिरे दंशयाञ्चकृषे दंशयाञ्चक्राथे दंशयाञ्चकृढ्वे दंशयाञ्चक्रे दंशयाञ्चक्रिवहे दंशयाञ्चक्रिमहे भुवः अनुप्रयोगे दंशयां बभूव दंशयां बभूवतुः दंशयां बभूवुः दंशयां बभूविथ दंशयां बभूवथुः दंशयां बभूव दंशयां बभूव दंशयां बभूविव दंशयां बभूविम असः अनुप्रयोगे दंशयामास दंशयामासतुः दंशयामासुः दंशयामासिथ दंशयामासथुः दंशयामास दंशयामास दंशयामासिव दंशयामासिम ततः लुटि दंशयिता दंशयितारौ दंशयितारः दंशयितासि दंशयितास्थः दंशयितास्थ दंशयितास्मि दंशयितास्वः दंशयितास्मः लृटि दंशयिष्यते दंशयिष्येते दंशयिष्यन्ते दंशयिष्यसे दंशयिष्येथे दंशयिष्यध्वे दंशयिष्ये दंशयिष्यावहे दंशयिष्यामहे लोटि दंशयतां दंशयेतां दंशयन्तां दंशयस्व दंशयेथां दंशयध्वं दंशयै दंशयावहै दंशयामहै लङि अदंशयत अदंशयेताम् अदंशयन्त अदंशयथाः अदंशयेथाम् अदंशयध्वम् अदंशये अदंशयावहि अदंशयामहि विधिलिङि दंशयेत दंशयेयातां दंशयेरन् दंशयेथाः दंशयेयाथां दंशयेध्वं दंशयेय दंशयेवहि दंशयेमहि आशीर्लिङि दंशयिषीष्ठ दंशयिषीयास्तां दंशयिषीरन् दंशयिषीष्ठाः दंशयिषीयास्थां दंशयिषीढ्वं दंशयिषीय दंशयिषीवहि दंशयिषीमहि लुङि अददंशत अददंशताम् अददंशेताम् अददंशन्त मध्यमपुरुषे अददंशथाः अददंशेथाम् अददंशध्वम् अददंशे अददंशावहि अददंशामहि लृङि अदंशयिष्यत अदंशयिष्येताम् अदंशयिष्यन्त अदंशयिष्यथाः अदंशयिष्येथाम् अदंशयिष्यध्वम् अदंशयिष्ये अदंशयिष्यावहि अदंशयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे कथयति व्याख्यात मूले इदित्वान् निजभावे दंशति नाम इदित्करणं णिचः पाक्षिकत्वे लिङ्गं खलु अतः तत्र णिजभावपक्षे परस्मैपदिनः एव रूपाणि भवन्ति तत्र विमर्शः करिष्यते कुतः भवन्ति इति आदौ रूपाणि वदामः लटि
दंशति दंशतः दंशन्ति दंशसि दंशतः दंशतः दंशामि दंशावः दंशामः। लिटि ददंश ददंशतुः ददंशुः ददंशिथ ददंशथुः ददंश ददंश ददंशिव ददंशिम। लुटि दंशिता दंशितारौ दंशितारः दंशितासि दंशितास्थः दंशितास्थः दंशितास्मि दंशितास्वः दंशितास्मः। लृटि दंशिष्यति दंशिष्यतः दंशिष्यतः दंशिष्यन्ति दंशिष्यसि दंशिष्यथः दंशिष्यथः दंशिष्यामि दंशिष्यावः दंशिष्यामः। लोटि दंशतु दंशतात दंशतां दंशन्तु दंश दंशतात दंशतं दंशत दंशानि दंशाव दंशामः। लङि अदंशत् अदंशताम् अदंशन् अदंशः अदंशतम् अदंशत अदंशम् अदंशाव अदंशाम। विधिलिङि दंशेत् दंशेतां दंशेयुः दंशेः दंशेतं दंशेत दंशेयं दंशेव दंशेम। आशीर्लिङि दंश्यात् दंश्यास्तां दंश्यासुः दंश्याः दंश्यास्तं दंश्यास्त दंश्यासं दंश्यास्व दंश्यास्म इति इमानि रूपाणि भवन्ति। आम्, अत्र कश्चन विचारः व्याख्याता कथयति पश्यन्तु। ननु दशिदंशने निजभावे दंशतीति कथम्? आकुस्मीयत्वेन निजभावेऽपि तमोदुर्वारत्वात् वा न वा? आकुस्मीयः खलु, आकुस्मीयास्तु आत्मनेपदिनः भवन्ति खलु, नित्यात्मनेपदित्वं तेषां विहितं खलु। अतः कथम् अत्र परस्मैपदे उदाहृतं दंशतीति इत्यतः आह आकुस्मीयमिति मूले पश्यन्तु। आकुस्मीयम् आत्मनेपदं णिचसंयोगेनैव इति व्याख्यातारः। नाम णिचसंयोगेनैव आकुस्मीयम् आत्मनेपदं णिचसंयोगः नाम यस्मिन् पक्षे णिच नास्ति तत्र तु आत्मनेपदत्वमपि न भवति, परस्मैपदत्वमेव भवन्ति इति कथयन्ति इति। एवं खलु। इदानीम् अत्र अन्यः कश्चन विचारः किं दंशसंजसंजांस्यपि इति नलोपमाशङ्क्य आह नलोपे सञ्जीति मूले पश्यन्तु। नलोपे सञ्जि साहचर्यात् भ्वादेरेव ग्रहणं भ्वादिरेव नलोपार्थं गृह्यते। तत्रैव दशति दशतः दशन्ति, अत्र न। कुतः सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् इति न्यायात्। सम्यक् इति कश्चन विशेषः अत्र वर्तते। अस्तु, इतः इदानीम् अग्रिमं धातुं वयं पश्यन्तः स्मः। अग्रे धातुः वर्तते दसिदर्शनदंशनयोः इति, अयमपि इदित् वर्तते। अतः दंसयते दंसति इति रूपद्वयं मूले प्रदत्तं वर्तते। आदौ णिचः पक्षे रूपाणि वदामः। तत्र दंसयते दंसयेते दंसयन्ते दंसयसे दंसयेथे दंसयध्वे दंसये दंसयावहे दंसयामहे। ततः लिटि दंसयाञ्चक्रे दंसयाञ्चक्राते दंसयाञ्चक्रिरे दंसयाञ्चकृषे दंसयाञ्चक्राथे दंसयाञ्चकृड्ढे दंसयाञ्चक्रे दंसयाञ्चकृवहे दंसयाञ्चकृमहे। भुवः अनुप्रयोगे दंसयां बभूव दंसयां बभूवतुः दंसयां बभूवुः दंसयां बभूविथ दंसयां बभूवत्थुः दंसयां बभूव दंसयां बभूव दंसयां बभूविव दंसयां बभूविम। ततः असः अनुप्रयोगे दंसयामास दंसयामासतुः दंसयामासुः दंसयामासिथ दंसयामासथुः दंसयामास दंसयामास दंसयामासिव दंसयामासिम। लुटि दंसयिता दंसयितारौ दंसयितारः दंसयितासि दंसयितास्थः दंसयितास्थ दंसयितास्मि दंसयितास्वः दंसयितास्मः। आम्, लृटि दंसयिष्यते दंसयिष्येते दंसयिष्यन्ते दंसयिष्यसे दंसयिष्येथे दंसयिष्यध्वे दंसयिष्ये दंसयिष्यावहे दंसयिष्यामहे। लोटि दंसयतां दंसयेतां दंसयन्तां दंसयस्व दंसयेथां दंसयध्वं दंसये दंसया दंसयै दंसयावहै दंसयामहै। लङि अदंसयत अदंसयेताम् अदंसयन्त अदंसयथाः अदंसयेथाम् अदंसयध्वम् अदंसये अदंसयावहि अदंसयामहि। ततः तत्र विधिलिङि दंसयेत दंसयेयातां दंसयेरन् दंसयेथाः दंसयेयाथां दंसयेध्वं दंसयेय दंसयेवहि दंसयेमहि। आशीर्लिङि दंसयिषीष्ठ
दंसयिषीय दंसयिषीवहि दंसयिषीमहि ततः लङि अददंसता नैव लुङि अददंसता अददंसेताम् अददंसन्त अददंसथाः अददंसेथाम् अददंसध्वम् अददंसे अददंसावहि अददंसामहि ततः लृङि अदंसयिष्यत अदंसयिष्येताम् अदंसयिष्यन्त अदंसयिष्यथाः अदंसयिष्येथाम् अदंसयिष्यध्वम् अदंसयिष्ये अदंसयिष्यावहे वहि अदंसयिष्यामहि ततः लिटि परस्मैपदिनः नाम णिजभावे परस्मैपदिनः एव भविष्यन्ति इति सिद्धान्तः अधुनैव पठितः। अतः तत्र दंसति दंसतः दंसन्ति दंससि दंसथः दंसथः दंसामि दंसावः दंसामः इति लिटि ददंस ददंसतुः ददंसुः ददंसिथ ददंसथुः ददंस ददंस ददंसिव ददंसिम आत्मने लुटि दंसिता दंसितारो दंसितारः दंसितासि दंसितास्थः दंसितास्थः दंसितास्मि दंसितास्वः दंसितास्मः लृटि दंसिष्यति दंसिष्यतः दंसिष्यन्ति दंसिष्यसि दंसिष्यथः दंसिष्यथः दंसिष्यामि दंसिष्यावः दंसिष्यामः लोटि दंसतु दंसतात दंसतां दंसन्तु दंसतात दंसतं दंसत दंसानि दंसाव दंसाम लङि अदंसत् अदंसताम् अदंसन् अदंसः अदंसतम् अदंसत अदंसम् अदंसाव अदंसाम विधिलिङि दंसेत् दंसेतां दंसेयुः दंसेः दंसेतं दंसेत दंसेयं दंसेव दंसेम आशिलिङि दंस्यात् दंस्यास्तां दंस्यासुः दंस्याः दंस्यास्तं दंस्यास्त दंस्यासं दंस्यास्व दंस्यास्म लुङि अदंसीत् अदंसिष्टाम् अदंसिषुः अदंसीः अदंसिष्टम् अदंसिष्टा अदंसिषम् अदंसिष्व अदंसिष्म लृङि अदंसिष्यत् अदंसिष्यताम् अदंसिष्यतम् अदंसिष्यत अदंसिष्यः अदंसिष्यतम् अदंसिष्यत् पुनः वदामि अदंसिष्यत् अदंसिष्यताम् अदंसिष्यन् अदंसिष्यः अदंसिष्यतम् अदंसिष्यत अदंसिष्यम् अदंसिष्याव अदंसिष्याम एतमेव धातुं केचन दश इति रूपेणापि कथयन्ति अतः कथयति दश इत्यप्येके एवं खलु दर्शनदंशनयोः अर्थयोः तत्र णिचि उपदः वृद्धौ दासि इति धातुः भवति तस्य लटि दासयते दासयेते दासयन्ते दासयसे दासयेथे दासयध्वे दासये दासयावहे दासयामहे इति इमानि रूपाणि भवन्ति ततः लिटि दासयाञ्चक्रे दासयाञ्चक्राते दासयाञ्चक्रिरे दासयाञ्चक्रिषे दासयाञ्चक्राथे दासयाञ्चक्रिढ्वे दासयाञ्चक्रे दासयाञ्चक्रिवहे दासयाञ्चक्रिमहे भुवः अनुप्रयोगे दासयां बभूव दासयां बभूवतुः दासयां बभूवुः दासयां बभूविथ दासयां बभूवथुः दासयां बभूव दासयां बभूव दासयां बभूविव दासयां बभूविम असः अनुप्रयोगे दासयामास दासयामासतुः दासयामासुः दासयामासिथ दासयामासथुः दासयामास दासयामास दासयामासिव दासयामासिम लुटि परस्मैपदपक्षे दासयिता दासयितारौ दासयितारः दासयितासि दासयितास्थः दासयितास्थ दासयितास्मि दासयितास्वः दासयितास्मः आत्मनेपदपक्षे नैव आत्मनेपदे पदिनः एव भवन्ति रूपाणि आत्मनेपदीनि एव लृटि दासयिष्यते दासयिष्येते दासयिष्यन्ते दासयिष्यसे दासयिष्येथे दासयिष्यध्वे दासयिष्ये दासयिष्यावहे दासयिष्यामहे लोटि दासयतां दासयेतां दासयन्तां दासयस्व दासयेथां दासयध्वं दासयै दासयावहै दासयामहै लङि अदासयत अदासयेताम् अदासयन्त अदासयथाः अदासयेथाम् अदासयध्वम् अदासये अदासयावहि अदासयामहि विधिलिङि दासयेत दासयेयातां दासयेरन् दासयेथाः दासयेयाथां दासयेध्वं दासयेय दासयेवहि दासयेमहि लृङि दासयीषीष्ट दासयीषीयास्तां दासयीषीरन् दासयीषीष्ठाः दासयीषीयास्थां दासयीषीढ्वं दासयीषीय दासयीषीवहि दासयीषीमहि लुङि अदीदसत अदीदसेताम् अदीदसन्त अदीदसथाः अदीदसेथाम् अदीदसध्वम् अदीदसे अदीदसावहि अदीदसामहि लृङि अदासयिष्यत अदासयिष्येताम् अदासयिष्यन्त अदासयिष्यथाः अदासयिष्येथाम् अदासयिष्यध्वम् अदासयिष्ये अदासयिष्यावहि अदासयिष्यामहि इति इमानि रूपाणि भवन्ति ततः अग्रे डप डिप सङ्घाते सङ्घातार्थे एतद्धातुद्वयं वर्तते अत्र डपधातोः
आम् णिचि परतः उपधः वृद्धौ डापि इति धातुः भवति, नाम ण्यन्तः धातुः डापि। तस्य आम् लटिपरस्मैपदपक्षे डापयते डापयेते डापयन्ते डापयसे डापयेथे डापयध्वे डापये डापयावहे डापयामहे लिटि। डापयाञ्चक्रे डापयाञ्चक्राते डापयाञ्चक्रिरे डापयाञ्चक्रुषे डापयाञ्चक्राथे डापयाञ्चक्रुध्वे डापयाञ्चक्रे डापयाञ्चक्रुवहे डापयाञ्चक्रुमहे। भुवः अनुप्रयोगे डापयां बभूव डापयां बभूवतुः डापयां बभूवुः डापयां बभूविथ डापयां बभूवत्थुः डापयां बभूव डापयां बभूव डापयां बभूविव डापयां बभूविम। तदनन्तरम् असः अनुप्रयोग डापयामास डापयामासतुः डापयामासुः डापयामासिथ डापयामासथुः डापयामास डापयामास डापयामासिव डापयामासिम। लुटि डापयिता डापयितारौ डापयितारः डापयितासे डापयितासाथे डापयिताध्वे डापयिताहे डापयितास्वहे डापयितास्महे। लृटि डापयिष्यते डापयिष्येते डापयिष्यन्ते डापयिष्यसे डापयिष्येथे डापयिष्यध्वे डापयिष्ये डापयिष्यावहे डापयिष्यामहे। लोटि डापयतु डापयतात् डापयतां डापयन्तु डापय डापयतात् डापयतं डापयत डापयानि डापयाव डापयाम। लङि अडापयता अडापयेताम् अडापयन्त अडापयथाः अडापयेथाम् अडापयध्वम् अडापये अडापयावहि अडापयामहि। विधिलिङि डापयेत डापयेयातां डापयेरन् डापयेथाः डापयेयाथां डापयेध्वं डापयेय डापयेवहि डापयेमहि। श्रीलिङि डापयीषीष्ट डापयीषीयास्तां डापयीषीरन् डापयीषीष्ठाः डापयीषीयास्थां डापयीषीध्वं डापयीषीय डापयीषीवहि डापयीषीमहि। लुङि अडीडपता अडीडपेताम् अडीडपन्त अडीडपथाः अडीडपेथाम् अडीडपध्वम् अडीडपे अडीडपावहि अडीडपामहि। लृङि अडापयिष्यत् अडापयिष्यताम् अडापयिष्यन् अडापयिष्यः अडापयिष्यतम् अडापयिष्यत अडापयिष्यम् अडापयिष्याव अडापयिष्याम। अग्रे अस्ति डिप अस्मिन्नेव अर्थे सङ्घातार्थे एव। अत्र णिचि लघुपदगुणे च सति डेपयति डेपयतः डेपयन्ति डेपयसि डेपयथः डेपयथ डेपयामि डेपयावः डेपयामः। आत्मनेपदपक्षे नैव। लिट्लकारे डेपयाञ्चक्रे डेपयाञ्चक्राते डेपयाञ्चक्रिरे डेपयाञ्चकृषे डेपयाञ्चक्राथे डेपयाञ्चकृध्वे डेपयाञ्चक्रे डेपयाञ्चकृवहे डेपयाञ्चकृमहे। भुवः अनुप्रयोगे डेपयां बभूव डेपयां बभूवतुः डेपयां बभूवुः डेपयां बभूविथ डेपयां बभूवथुः डेपयां बभूव डेपयां बभूव डेपयां बभूविव डेपयां बभूविम। असः अनुप्रयोगे डेपयामास डेपयामासतुः डेपयामासुः डेपयामासिथ डेपयामासथुः डेपयामास डेपयामास डेपयामासिव डेपयामासिम। लुटिपरस्मैपदपक्षे डेपयिता डेपयितारौ डेपयितारः डेपयितासि डेपयितास्थः डेपयितास्थ डेपयितास्मि डेपयितास्वः डेपयितास्मः। आत्मनेपदपक्षे डेपयिता डेपयितारौ डेपयितारः डेपयितासे डेपयितासाथे डेपयिताध्वे डेपयिताहे डेपयितास्वहे डेपयितास्महे। ततः लृटिपरस्मैपदपक्षे डेपयिष्यते डेपयिष्येते डेपयिष्यन्ते डेपयिष्यसे डेपयिष्येथे डेपयिष्यध्वे डेपयिष्ये डेपयिष्यावहे डेपयिष्यामहे। ततः लोटि डेपयतु डेपयतात् डेपयतां डेपयन्तु डेपय डेपयतात् डेपयतं डेपयत डेपयानि डेपयाव डेपयाम। आत्मनेपदपक्षे अडेपयत अडेपयताम् अडेपयन्त अडेपयथाः अडेपयेथाम् अडेपयध्वम् अडेपये अडेपयावहि अडेपयामहि। विधिलिङि डेपयेत डेपयेयातां डेपयेरन् डेपयेथाः डेपयेयाथां डेपयेध्वं डेपयेय डेपयेवहि डेपयेमहि। आशीलिङि डेपयीषीष्ट डेपयीषीयास्तां डेपयीषीरन् डेपयीषीष्ठाः डेपयीषीयास्थां डेपयीषीध्वं डेपयीषीय डेपयीषीवहि डेपयीषीमहि इति आशीर्लिङि। अधुना लुङि अडीडिपत् अडीडिपता अडीडिपेताम् अडीडिपन्त अडीडिपथाः अडीडिपेथाम् अडीडिपध्वम् अडीडिपे अडीडिपावहि अडीडिपामहि। लृङि अडेपयिष्यत अडेपयिष्यताम् अडेपयिष्यन्त अडेपयिष्यथाः अडेपयिष्येथाम् अडेपयिष्यध्वम् अडेपयिष्ये अडेपयिष्यावहि अडेपयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः
अग्रे धातुः वर्तते तत्रि कुटुम्बधारणे इति। एवं खलु। अत्र कश्चन सिद्धान्तः अपि नाम कश्चन विचारः अपि उच्यमानः अस्ति। तत्र उच्यते चान्द्राः धातुद्वयमिति मत्वा कुटुम्बयते इत्युदाहरन्ति। नाम तत्रि इति एकं कुटुम्ब इति अपरम् इति केचन नाम चान्द्रवैयाकरणः तथा उदाहरन्ति। अस्तु, तत्र वयम् एतादृशव्याख्यानं पुरस्कृत्यापि रूपाणि वदिष्यामः। आदौ तावत् तत्रि इत्यस्य रूपाणि वदिष्यामः। तत्र इदित्वान्नुमि सति तन्त्री इति धातुः जायते। समीचीनम्। अतः तत्र णिच् पक्षे आत्मनेपदरूपाणि भविष्यन्ति। इदित्करणं णिचः पाक्षिकत्वलिङ्गमिति कृत्वा परस्मैपदपक्षे अपि रूपाणि भविष्यन्ति। तत्र लटि परस्मैपदपक्षे तन्त्रयते तन्त्रयेते तन्त्रयन्ते तन्त्रयसे तन्त्रयेथे तन्त्रयध्वे तन्त्रये तन्त्रयावहे तन्त्रयामहे। मया लटि परस्मैपदपक्षे इति उक्तं, तथा नास्ति। आत्मनेपदपक्षे एव सर्वाणि रूपाणि सन्ति। अतः तं प्रमादं परिष्कुर्वन्तु। अस्तु, लिटि तन्त्रयान् चक्रे तन्त्रयान् चक्राते तन्त्रयान् चक्रिरे तन्त्रयान् चक्रुषे तन्त्रयान् चक्राथे तन्त्रयान् चक्रुड्भे तन्त्रयान् चक्रे तन्त्रयान् चक्रुवहे तन्त्रयान् चक्रुमहे। भुवः अनुप्रयोगे तन्त्रयां बभूव तन्त्रयां बभूवतुः तन्त्रयां बभूवुः तन्त्रयां बभूविथ तन्त्रयां बभूवथुः तन्त्रयां बभूव तन्त्रयां बभूव तन्त्रयां बभूविव तन्त्रयां बभूविम। असः अनुप्रयोगे तन्त्रयामास तन्त्रयामासतुः तन्त्रयामासुः तन्त्रयामासिथ तन्त्रयामासथुः तन्त्रयामास तन्त्रयामास तन्त्रयामासिव तन्त्रयामासिम। लुटि तन्त्रयिता तन्त्रयितारौ तन्त्रयितारः तन्त्रयितासि तन्त्रयितासे तन्त्रयितासाथे तन्त्रयिताध्वे तन्त्रयिताहे तन्त्रयितास्वहे तन्त्रयितास्महे। लृटि तन्त्रयिष्यते तन्त्रयिष्येते तन्त्रयिष्यन्ते तन्त्रयिष्यसे तन्त्रयिष्येथे तन्त्रयिष्यध्वे तन्त्रयिष्ये तन्त्रयिष्यावहे तन्त्रयिष्यामहे। लोटि तन्त्रयतु तन्त्रयतात तन्त्रयतां तन्त्रयन्तु तन्त्रय तन्त्रयतात तन्त्रयतं तन्त्रयत तन्त्रयाणि तन्त्रयाव तन्त्रयाम। लङि अतन्त्रयत अतन्त्रयेताम् अतन्त्रयन्त अतन्त्रयथाः अतन्त्रयेथाम् अतन्त्रयध्वम् अतन्त्रये अतन्त्रयावहि अतन्त्रयामहि। ततः विधिलिङि तन्त्रयेत तन्त्रयेयातां तन्त्रयेरन् तन्त्रयेथाः तन्त्रयेयाथां तन्त्रयेध्वं तन्त्रयेय तन्त्रयेवहि तन्त्रयेमहि। आशीर्लिङि तन्त्रयिषीष्ट तन्त्रयीषीयास्तां तन्त्रयीषीरन् तन्त्रयीषीष्ठाः तन्त्रयीषीयास्थां तन्त्रयीषीढ्वं तन्त्रयीषीय तन्त्रयीषीवहि तन्त्रयीषीमहि। लुङि अततन्त्रता अततन्त्रेताम् अततन्त्रन्त अततन्त्रथाः अततन्त्रेथाम् अततन्त्रध्वम् अततन्त्रे अततन्त्रावहि अततन्त्रामहि। लृङि अतन्त्रयिष्यत अतन्त्रयिष्येताम् अतन्त्रयिष्यन्त अतन्त्रयिष्यथाः अतन्त्रयिष्येथाम् अतन्त्रयिष्यध्वम् अतन्त्रयिष्ये अतन्त्रयिष्यावहि अतन्त्रयिष्यामहि। तदनन्तरं णिजभावपक्षे लटि तन्त्रति तन्त्रतः तन्त्रन्ति तन्त्रसि तन्त्रथः तन्त्रथ तन्त्रामि तन्त्रावः तन्त्रामः। लिटि ततन्त्र ततन्त्रतुः ततन्त्रुः ततन्त्रिथ ततन्त्रथुः ततन्त्र ततन्त्र ततन्त्रिव ततन्त्रिम। लुटि तन्त्रिता तन्त्रितारौ तन्त्रितारः तन्त्रितासि तन्त्रितास्थः तन्त्रितास्थः तन्त्रितास्मि तन्त्रितास्वः तन्त्रितास्मः। तदनन्तरं लृटि तन्त्रिष्यति तन्त्रिष्यतः तन्त्रिष्यन्ति तन्त्रिष्यसि तन्त्रिष्यथः तन्त्रिष्यथ तन्त्रिष्यामि तन्त्रिष्यावः तन्त्रिष्यामः। लोटि तन्त्रतु तन्त्रतात तन्त्रतां तन्त्रन्तु तन्त्रतन्त्रतात तन्त्रतं तन्त्रता तन्त्राणि तन्त्राव तन्त्राम। लङि अतन्तत् अतन्त्रताम् अतन्त्रन् अतन्त्रः अतन्त्रतम् अतन्त्रत अतन्त्रम् अतन्त्राव अतन्त्राम। विधिलिङि तन्त्रे तन्त्रेतां तन्त्रेयुः तन्त्रेः तन्त्रेतं तन्त्रेत तन्त्रेयं तन्त्रेव तन्त्रेम। आशीर्लिङि तन्त्र्यात् तन्त्र्यास्तां तन्त्र्यासुः तन्त्र्याः तन्त्र्यास्तं तन्त्र्यास्ता तन्त्र्यासं तन्त्र्यास्व तन्त्र्यास्म। लुङि अतन्त्रीत् अतन्त्रिष्टाम् अतन्त्रिषुः अतन्त्रीः अतन्त्रिष्टम् अतन्त्रिष्ट अतन्त्रिषम् अतन्त्रिष्व अतन्त्रिष्म।
तदनन्तरं लृङि अतन्त्रिष्यत् अतन्त्रिष्यताम् अतन्त्रिष्यन् अतन्त्रिष्यः अतन्त्रिष्यतम् अतन्त्रिष्यत अतन्त्रिष्यम् अतन्त्रिष्याव अतन्त्रिष्याम। एवं चान्द्राः नाम व्याकरणानुयायिनः कुटुम्ब इति धातुमपि अत्र पृथक् पठन्ति। तेषां मते तर्हि णिचि सति कुटुम्बी इति धातुः भवति। अतः कुटुम्बी इति धातोः लटि कुटुम्बयते कुटुम्बयेते कुटुम्बयन्ते कुटुम्बयसे कुटुम्बयेथे कुटुम्बयध्वे कुटुम्बये कुटुम्बयावहे कुटुम्बयामहे। एवं खलु। लिटि कुटुम्बयाञ्चक्रे कुटुम्बयाञ्चक्राते कुटुम्बयाञ्चक्रिरे कुटुम्बयाञ्चक्रिषे कुटुम्बयाञ्चक्राथे कुटुम्बयाञ्चक्रिड्वे कुटुम्बयाञ्चक्रे कुटुम्बयाञ्चक्रिवहे कुटुम्बयाञ्चक्रिमहे। भुवः अनुप्रयोगे कुटुम्बयां बभूव कुटुम्बयां बभूवतुः कुटुम्बयां बभूवुः कुटुम्बयां बभूविथ कुटुम्बयां बभूवथुः कुटुम्बयां बभूव कुटुम्बयां बभूव कुटुम्बयां बभूविव कुटुम्बयां बभूविम। असः अनुप्रयोगे कुटुम्बयामास कुटुम्बयामासतुः कुटुम्बयामासुः कुटुम्बयामासिथ कुटुम्बयामासतुः कुटुम्बयामास कुटुम्बयामास कुटुम्बयामासिव कुटुम्बयामासिम। लुटि कुटुम्बयिता कुटुम्बयितारो कुटुम्बयितारः कुटुम्बयितासि कुटुम्बयितास्थः नैव कुटुम्बयितासे कुटुम्बयितासाथे कुटुम्बयिताध्वे कुटुम्बयिताहे कुटुम्बयितास्वहे कुटुम्बयितास्महे। लृटि कुटुम्बयिष्यते कुटुम्बयिष्येते कुटुम्बयिष्यन्ते कुटुम्बयिष्यसे कुटुम्बयिष्येथे कुटुम्बयिष्यध्वे कुटुम्बयिष्ये कुटुम्बयिष्यावहे कुटुम्बयिष्यामहे। लोटि कुटुम्बयतां कुटुम्बयेतां कुटुम्बयन्तां कुटुम्बयस्व कुटुम्बयेथां कुटुम्बयध्वं कुटुम्बये कुटुम्बयावहे वहि नैव कुटुम्बयै कुटुम्बयावहै कुटुम्बयामहै। लङि अकुटुम्बयता अकुटुम्बयताम् अकुटुम्बयेताम् अकुटुम्बयन्त अकुटुम्बयथाः अकुटुम्बयेथाम् अकुटुम्बयध्वम् अकुटुम्बये अकुटुम्बयावहि अकुटुम्बयामहि। तथा चेत् धारणे इत्येव अर्थः भवति। अस्तु, नाम यदि विच्छित्य कुटुम्बधातुः अपि पठ्यते इति भावः। विधिलिङि कुटुम्बयेत कुटुम्बयेयातां कुटुम्बयेरन् कुटुम्बयेथाः कुटुम्बयेयाथां कुटुम्बयेध्वं कुटुम्बयेय कुटुम्बयेवहि कुटुम्बयेमहि। आशीर्लिङि कुटुम्बयीशीष्ट कुटुम्बयीशीयास्तां कुटुम्बयीशीरन् कुटुम्बयीशीष्ठाः कुटुम्बयीशीयास्थां कुटुम्बयीशीढ्वं कुटुम्बयीशीय कुटुम्बयीशीवहि कुटुम्बयीशीमहि। लुङि अचुकुटुम्बत अचुकुटुम्बेताम् अचुकुटुम्बन्त अचुकुटुम्बथाः अचुकुटुम्बेथाम् अचुकुटुम्बध्वम् अचुकुटुम्बे अचुकुटुम्बावहि अचुकुटुम्बामहि। लृङि अकुटुम्बयिष्यत अकुटुम्बयिष्यताम् अकुटुम्बयिष्यन्त अकुटुम्बयिष्यः अकुटुम्बयिष्येथाम् अकुटुम्बयिष्यध्वम् अकुटुम्बयिष्ये अकुटुम्बयिष्यावहि अकुटुम्बयिष्यामहि इति अत्र रूपाणि अस्य धातोः भवन्ति। अस्तु, अग्रे मत्रिगुप्तपरिभाषणे इत्युच्यते। इदित्वात् नुं भवति। आत्मनेपदपक्षे रूपाणि णिचि परतः भविष्यन्ति। णिजभावपक्षे तु परस्मैपदे एव रूपाणि। तत्र लटि मन्त्रयते मन्त्रयेते मन्त्रयन्ते मन्त्रयसे मन्त्रयेथे मन्त्रयध्वे मन्त्रये मन्त्रयावहे मन्त्रयामहे। लिटि मन्त्रयाञ्चक्रे मन्त्रयाञ्चक्राते मन्त्रयाञ्चक्रिरे मन्त्रयाञ्चकृषे मन्त्रयाञ्चक्राथे मन्त्रयाञ्चक्रिड्वे मन्त्रयाञ्चक्रे मन्त्रयाञ्चक्रिवहे मन्त्रयाञ्चक्रिमहे। भुवः अनुप्रयोगे मन्त्रयां बभूव मन्त्रयां बभूवतुः मन्त्रयां बभूवुः मन्त्रयां बभूविथ मन्त्रयां बभूवथुः मन्त्रयां बभूव मन्त्रयां बभूव मन्त्रयां बभूविव मन्त्रयां बभूविम। असः अनुप्रयोगे मन्त्रयामास मन्त्रयामासतुः मन्त्रयामासुः मन्त्रयामासिथ मन्त्रयामासतुः मन्त्रयामास मन्त्रयामास मन्त्रयामासिव मन्त्रयामासिम। लुटि
मंत्रयिता मंत्रयितारो मंत्रयितारः मंत्रयितासि मंत्रयितास्थः मंत्रयितास्थ मंत्रयितास्मि मंत्रयितास्वः मंत्रयितास्मः। नैव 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 आत्मनेपदेव खलु मंत्रयिता मंत्रयितारो मंत्रयितारा मंत्रयितासे मंत्रयितासाथे मंत्रयिताध्वे मंत्रयिताहे मंत्रयितास्वहे मंत्रयितास्महे। लृटि मंत्रयिष्यते मंत्रयिष्येते मंत्रयिष्यन्ते मंत्रयिष्यसे मंत्रयिष्येथे मंत्रयिष्यध्वे मंत्रयिष्ये मंत्रयिष्यावहे मंत्रयिष्यामहे। लोटि मंत्रयतां मंत्रयेतां मंत्रयन्तां मंत्रयस्व मंत्रयेथां मंत्रयध्वं मंत्रयै मंत्रयावहै मंत्रयामहै। लङि अमन्त्रयत अमन्त्रयेताम् अमन्त्रयन्त अमन्त्रयथाः अमन्त्रयेथाम् अमन्त्रयध्वम् अमन्त्रये अमन्त्रयावहि अमन्त्रयामहि। विधिङि मंत्रयेत मंत्रयेयातां मंत्रयेरन् मंत्रयेथाः मंत्रयेयाथां मंत्रयेध्वं मंत्रयेय मंत्रयेवहि मंत्रयेमहि। आशीर्लिङ्गि मंत्रयीषीष्ट मंत्रयीषीयास्तां मंत्रयीषीरन् मंत्रयीषीष्ठाः मंत्रयीषीयास्तां मंत्रयीषीढ्वं मंत्रयीषीय मंत्रयीषीवहि मंत्रयीषीमहि। लुङि अममन्त्रत अममन्त्रेताम् अममन्त्रन्त अममन्त्रथाः अममन्त्रेथाम् अममन्त्रध्वम् अममन्त्रे अममन्त्रावहि अममन्त्रामहि। लृङि अमन्त्रयिष्यत अमन्त्रयिष्येताम् अमन्त्रयिष्यन्त अमन्त्रयिष्यथाः अमन्त्रयिष्येथाम् अमन्त्रयिष्यध्वम् अमन्त्रयिष्ये अमन्त्रयिष्यावहि अमन्त्रयिष्यामहि। निजभावपक्षे लटि मंत्रति मंत्रतः मंत्रन्ति मंत्रसि मंत्रथः मंत्रथ मंत्रामि मंत्रावः मंत्रामः। लिटि ममन्त्र ममन्त्रतुः ममन्त्रुः ममन्त्रिथ ममन्त्रथुः ममन्त्र ममन्त्र ममन्त्रिव ममन्त्रिम। लुटि मंत्रिता मंत्रितारो मंत्रितारः मंत्रितासि मंत्रितास्थः मंत्रितास्थ मंत्रितास्मि मंत्रितास्वः मंत्रितास्मः। लृटि मंत्रिष्यति मंत्रिष्यतः मंत्रिष्यन्ति मंत्रिष्यसि मंत्रिष्यत्थः मंत्रिष्यथ मंत्रिष्यामि मंत्रिष्यावः मंत्रिष्यामः। लोटि मंत्रतु मंत्रतां मंत्रतं मंत्रतु मंत्रतां मंत्रतं मंत्रतु मंत्रतात् मंत्रतं मंत्रतां पुनः वदामि मंत्रतु मंत्रतात् मंत्रतां मंत्रन्तु मंत्रमंत्रतात् मंत्रतं मंत्रत मंत्राणि मंत्राव मंत्राम। लङि अमन्त्रत् अमन्त्रताम् अमन्त्रन् अमन्त्रः अमन्त्रतम् अमन्त्रत अमन्त्रम् अमन्त्राव अमन्त्राम। विधिङि मन्त्रेत् मन्त्रेतां मन्त्रेयुः मन्त्रेह मन्त्रेतं मन्त्रेत मन्त्रेयं मन्त्रेव मन्त्रेम। आशीर्लिङ्गि मन्त्र्यात् मन्त्र्यास्तां मन्त्र्यासुः मन्त्र्याः मन्त्र्यास्तं मन्त्र्यास्त मन्त्र्यासं मन्त्र्यास्व मन्त्र्यास्म। लुङि अमन्त्रीत् अमन्त्रिष्टाम् अमन्त्रिषुः अमन्त्रीः अमन्त्रिष्टम् अमन्त्रिष्ट अमन्त्रिषम् अमन्त्रिष्व अमन्त्रिष्म। लृङि अमन्त्रिष्यत् अमन्त्रिष्यताम् अमन्त्रिष्यन् अमन्त्रिष्यः अमन्त्रिष्यतम् अमन्त्रिष्यत अमन्त्रिष्यम् अमन्त्रिष्याव अमन्त्रिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति स्पश ग्रहणसंश्लेषणयोः इति। ग्रहणार्थकः संश्लेषणार्थकश्च अयं धातुः भवति। अस्य तदेव नाम णिचि क्षन्तव्यः णिचि उपधावृद्धिः अत्र द्रष्टव्यः। अतः धातुः जायते स्पाशि। अतः लटि परस्मैपदपक्षे स्पाशयते स्पाशयेते स्पाशयन्ते स्पाशयसे क्षन्तव्यः परस्मैपदिनः आत्मनेपदिनः एव। स्पाशयते स्पाशयेते स्पाशयन्ते स्पाशयसे स्पाशयेथे स्पाशयध्वे स्पाशये स्पाशयावहे स्पाशयामहे। लिटि चक्रे स्पाशयान् चक्राते स्पाशयान् चक्रिरे स्पाशयान् चकृषे स्पाशयान् चक्राथे स्पाशयान् चक्रिढ्वे स्पाशयान् चक्रे स्पाशयान् चक्रुवहे स्पाशयान् चक्रिमहे। भुवः पक्षे भुवः अनुप्रयोगे स्पाशयां बभूव स्पाशयां बभूवतुः स्पाशयां बभूवुः स्पाशयां बभूविधः स्पाशयां बभूवतुः स्पाशयां बभूव स्पाशयां बभूव स्पाशयां बभूविव स्पाशयां बभूविम। असः अनुप्रयोगे स्पाशयामास स्पाशयामासतुः स्पाशयामासुः स्पाशयामासिथः स्पाशयामासतुः स्पाशयामास स्पाशयामास स्पाशयामासिव स्पाशयामासिम। लुटि स्पाशयिता स्पाशयितारो स्पाशयितारः स्पाशयितासि स्पाशयितासे स्पाशयितासाथे स्पाशयिताध्वे स्पाशयिताहे स्पाशयितास्वहे स्पाशयितास्महे। लृटि स्पाशयिष्यते स्पाशयिष्येते स्पाशयिष्यन्ते स्पाशयिष्यसे स्पाशयिष्येथे स्पाशयिष्यध्वे स्पाशयिष्ये स्पाशयिष्यावहे स्पाशयिष्यामहे। लोटि स्पाशयतु स्पाशयतात् स्पाशयतां स्पाशयन्तु नैव लोटि
स्पाशयतां स्पाशयेतां स्पाशयन्तां स्पाशयस्व स्पाशयेथां स्पाशयध्वं स्पाशयै स्पाशयावहै स्पाशयामहै लङि अस्पाशयता अस्पाशयेताम् अस्पाशयन्त अस्पाशयथाः अस्पाशयेथाम् अस्पाशयध्वम् अस्पाशये अस्पाशयावहि अस्पाशयामहि तत्र विधिलिङ्गि स्पाशयेत स्पाशयेयातां स्पाशयेरन् स्पाशयेथाः स्पाशयेयाथां स्पाशयेध्वं स्पाशयेय स्पाशयेवहि स्पाशयेमहि आशीलिङ्गि स्पाशयीषीष्ट स्पाशयीषीयास्तां स्पाशयीषीरन् स्पाशयीषीष्ठाः स्पाशयीषीयास्तां स्पाशयीषीढ्वं स्पाशयीषीय स्पाशयीषीवहि स्पाशयीषीमहि लुङि कथयति व्याख्याता स्पशग्रहणेति अग्रे कथयति अपस्पशता कथयति अतस्मृदृत्वर सूत्रं पूर्वं पठितं खलु इति अभ्यासस्य अत्वम् इत्वापवादः इति भावः अतः तत्र अपस्पशता एवं खलु अपस्पशता अपस्पशेताम् अपस्पशन्त अपस्पशथाः अपस्पशेथाम् अपस्पशध्वम् अपस्पशे अपस्पशावहि अपस्पशामहि लृङि अस्पाशयिष्यता अस्पाशयिष्येताम् अस्पाशयिष्यन्त अस्पाशयिष्येथ अस्पाशयिष्येथा अस्पाशयिष्यथाः अस्पाशयिष्येथाम् अस्पाशयिष्यध्वम् अस्पाशयिष्ये अस्पाशयिष्यावहि अस्पाशयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति अद्यतनपाठः अत्रैव उपसंह्रियते श्रौत्रार्हन्ति च निरून्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्य पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 20 पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः